ओम श्री सीतारामचंद्राभ्यां नमः। प्रथम सर्गानुमता समुद्र शैलंघना मैनाकेन तस्य ततः सुरसाया पराजय सिंहकाया वधं कृत्वा तस्य दक्षिणतटे गमनं तत्र तेन लंका शोभाया निरीक्षणम्। ततो रावणनीताया सीताया शत्रुकर्षणा येष पद्मन्वेष्टुं चारणाचरिते पथि दुष्करं निष्प्रतिद्वन्द्वं चिकित्सन कर्म वानरः समुद्राग्रशिरो गिरिवो गवां पतिरिवावभो अथ वैदुर्यवर्णेषु साध्वलेषु महाबल धीरा सलिलकल्पेषु विचचार यथा सुखं द्विजान् वित्रासयन् दैवान् वृषापादपान् हरन् मृगान् शशुभं निघ्नन् प्रभृदैवकेसरी नीललोहितमान् ज्येष्ठा पद्मवर्णैश्चितासिते स्वभावसिद्धिर्विमलेर्धातुभिः समलङ्कृतं कामरूपिभिराविष्टमभीक्ष्णं सपरिच्छदे यक्षकिन्नरगन्धर्वे देवकल्पैः शपन्नगे शतस्य गिरिवर्जस्य तले नागवरायुते तिष्ठन् कपिवरस्तत्र हृदये नागे बाभवो ससुर्जाय महेन्द्राय पवनाय स्वयंभुवे भूतेभ्यः साञ्जलिं कृत्वा चकारगमने मतिमञ्जलिं प्राङ्मुखं कुर्वन् पवनायात्मयोनये ततो हि बभृदे गन्तुं दक्षिणां दिशं प्लवकप्रवेर्दृष्टा प्लवने कृतनिश्चया बभृदे रामवृद्ध्यर्थं समुद्रैव पर्वशु निष्प्रमाण शरीरः सन्लिलङ्घयिषुरर्णवं बाहुभ्यां पीडयामास चरणाभ्यां च पर्वतं सहस्रचालाचलस्यासु मुहूर्तं कपिपीडिता तरुणां पुष्पिताग्राणां सर्वं पुष्पमसादयत् तेन बाधमुक्तेन पुष्पोगेन सुगन्धिना सर्वथा संवृतः शैलो भवो पुष्पमयो यथा तेन चोत्तम वीर्येण पीड्यमानः स पर्वतः सलिलं सम्प्रसुस्रावमध्यमध्यैवद्वीपः पीड्यमानस्तु परिणा महेन्द्रस्तेन पर्वतः रीते निर्वर्तयामास काञ्चनाञ्जनराजति मुमोच च शिलाः शैलो विशाला समना शिला मध्यमेनार्चिषा जुष्टो धूम्राजिरिवानल हरिणा पीड्यमानानि सर्वतः गुहाविष्टानि सत्त्वानि विनेदुर्विकृतैश्वरैः स महान् सत्त्वसन्नादः शैल पीडा निमित्तिजा पृथ्वीं निमित्तजः पृथ्वीं पूरयामास दिशशोभवनानि च शिरोभिर्पृथ्वीर्नागा व्यक्तस्वस्तिकलक्षणे भवन्तः पावकं घोरं ददन् सुरदर्शनैः शिला ताः सदा सविशेर्दष्टा कुपितैस्तैर्महाशिला जज्ज्वलु पावको दीप्ता विविधुश्च सहस्रधा यानि तौसरजालानि तस्मिन् जातानि पर्वते विसघ्नान्यपि नागानां न शेको समितुं विषं विद्यते यं गिरिर्भूतैरिति मत्वा तपस्विना त्रस्ता विद्याधरास्तस्मात् उत्पेतु स्त्रीगणैषः वान् भूमिगतं हित्वा हेममाशो वाजनं वात्राणि च महाराणि कर्कांस हिरण्मयान् लेह्यानुच्चावचान् भग्जान् मांसानि विविधानि च आर्सवानि च चर्माणि खड्गांस कनकत्सरून् कृतकंठ गुणाक्षीवा रक्तमाल्यानुलेपना रक्ताक्षा पुष्कराक्षा स गगनं प्रतिपेदिरे हारनूपुरकेयूरा पारिहार्यधरा स्त्रिया विस्मिता समितास्तस्तुराकाशे रमणैषः दर्शयन्तो महाविद्यां विद्याधर्महर्षया सहिता सस्तुराकाशे वीक्षां चक्रुश्च पर्वतं शुश्रुभुश्च तथा शब्दं ऋषीणां भावितात्मनां चारणानां च सिद्धानां स्थितानां विमलेम्बरे एष पर्वतसंगासु हनुमान् मारुतात्मज तितिर्खति महावेग समुद्रं वरुणालयं रामार्थं वानरार्थं च चिकित्सन् कर्म दुष्करं समुद्रस्य परं पारं दुष्प्रापं प्राप्तुमिच्छति इति विद्याधरा वाचा श्रुत्वा तेषां तपस्विनां तमप्रमेयं ददृशो पर्वते वानरार्षभं दुद्वे च सर्वमानि च कम्पे चानरूपमा ननाद च महानादं सुमहानि वितो यदा अनुपूर्व्या च वृत्तं तल्लाङ्गुलं रवं वेश्यतम् अभूत्पतिष्यनां विचिक्षेप पक्षिराजीवोडगं तस्य लाङ्गुलमाविद्धमतिवेगस्य पृष्ठतः ददृशे गरुडेनेव ह्रियमानो महोडगा बाहु संस्तम्भयामास महापरिगसन्निभौ आससाद कपिः कट्यां चरणो सञ्चुकोच च संहृत्य च भुजौ श्रीमान् तथैव च शिरोधरां तेजः सत्त्वं तथा वीर्यं आविवेश स वीर्यवान् मार्गमालोकयन् दूरा दुर्धप्रणिहिते क्षणं रुरोधहृदये प्राणानाकाशमवलोकयन् पद्भ्यां दृढमवस्थानं कृत्वा स कपिकुञ्जरा निकुच्य कर्णो हनुमानुत्पतिष्यन् महाबलः वानरश्रेष्ठा इदं वचनमब्रवीत् यथा राघव निर्मुक्ता सरस्वसन विक्रमः गच्छेत् तद्वद् गमिष्यामि लङ्कां रावणपालिताम् नहि द्रक्ष्यामि यदि तां लङ्कायां जनकात्मजाम् अनेनैः वेगेन गमिष्यामि सुरालयं यदि वा त्रिदिवे सीतां न द्रक्ष्यामि कृतश्रमं बद्ध्वा राक्षसराजानाम् आनयिष्यामि रावणं षड्वथा कृतकार्योऽहं नेष्यामि स सीतया नयिष्यामि वा लङ्कां समुत्पाट्य स रावणमेव मुक्त्वा तु हनुमान् वानरोत्तमा उत्पपातात् वेगेन वेगवान् विचारयन् सुपर्णमिव चात्मानं येने स कविकुञ्जरा समुत्पतति वेगात् तु वेगात्ते नगरो हि न संहृत्य विद्वान् सर्वान् समुत्पेतु समन्ततः स मत्को यष्टिवकान् पादपान् पुष्पशालिन् उद्वहन्नुरुवेगेन जगाम विमलें भरे उरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयो प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवा तमुरुवेगुणमथिता शालास्यान्येन गोत्तमा अनुजग्मुढ हनुमन्तं सैन्याय महीपतिं सुपुष्पिताग्रे बहुवि पादपैरन्विता कवि हनुमान् पर्वताकार बहुवाद्भुतदर्शना सार्वन्तोत्तजे वृक्षा न्यमज्जलवनां भसि भयादि महेन्द्रस्य पर्वतावरुणालये स नानाकुस्मै किरणा कपि साङ्कुडकोडकै सुशुभे मेघशङ्का स कद्योतैरिव पर्वता विमुक्तास्तस्य वेगेन मुक्ता पुष्पा
पुष्पाणि ते द्रुमाभ्यवसीयन्त सलिले निवृत्तासु हृदो यथा लघुत्वेनोपपन्नं तद्विचित्रं सागरे पतत् ध्रुमाणां विविधं पुष्पं कपिवायु समीरितं ताराचित्मिवाकाशं प्रभवौ स महार्णव पुष्पोघेन सुगन्धेन नानावर्णेन वानरा भवौ मेघवैबुध्यन् वै विद्युद्गणविभूषिता तस्य मेघ समुद्भूते पुष्पे स्वयम् अदृश्यता ताराभिरिविरामाभिरुदिताभिरिवाम्बरं तस्यां वर्गतो बाहु ददृशा ते प्रसारितो पर्वताग्राद् विनिष्क्रान्तो पञ्चास्या विपन्नवौ पिबन्निबभौ चापि शोर्मिजालं महार्णवं पिपासुरिव चाकाशं ददृशे स महाकपि तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिण नैने विप्रकाशेते पर्वतस्था विवानलौ पिंगे पिंगाक्ष मुख्यस्य बृहति परिमण्डले चक्षुषी संप्रकाशित चन्द्रसूर्या विवस्थितौ मुखं नासिकया तस्य ताम्रया ताम्रमा बभौ सन्ध्यया समभिस्पृष्टं यथा स्यात् सूर्यमण्डलम् लांगूलं च समाविद्धं प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य सक्रध्वजिवोच्छ्रितं लांगूलचक्रो हनुमान् शुक्रधनुषो नीलात्मज व्यरोचत् महाप्राज्ञ परिवेशी बभास्कर स्फिग्देशे नातिताम्रेण रराज स महाकपि महता दारितेनेव गिरिर्गैरिकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरं कक्षान्तर्गतो वायुर्जीमुतिव गर्जति खे यथा निपतत्तुल्का उत्तरान्ताद् विनिश्चिता दृश्यते सानुबन्धा च तथा स कपिकुञ्जरा पतत्पतंग संकासो व्यायत सुषुभे कपि प्रवृद्धैव मातङ्गः कक्षया बध्यमानया उपरिष्ठात् शरीरेण छाया चावगाढया सागरे मारुताविष्टा नौरिवासी तदा कपि यं यं देशं समुद्रस्य जगाम स महाकपि स तु तस्याङ्गवेगेन सोन्मादि विलक्ष्यते सागरस्योर्मिजालानामुर्सा शैलपर्ष्मनाम् अभिघ्नस्तु महावेगपुप्लुवे स महाकपि कपिवातस्य बलवान् वेगवातस्य निर्गतः सागरं भीमनिर्ह्रादं कम्पयामास तुर्भृशं विकर्षन्नुर्मिजालानि बृहन्ति लवनां भसि पुप्लुवे कपि शार्दूलो विकरन् निवरोधसि मेरुमन्दर संकाशानुद्गतान् सुमहार्णवे अत्यक्रावन् महावेगस्तरङ्गान् गणयन्निव तस्य वेगसमुद्घोष्टं जलं सजलं तदा अम्बरस्थं बिभ्राजे शरदभ्रमिवा ततं तिमिनक्रजसा कूर्मा दृश्यन्ते विवृतास्तदा वस्त्रापकर्षणेनैव शरीराणि शरीरिणां क्रममानं समीक्ष्यात भुजगा सागरङ्गमाभ्यों नीतं कपिशार्दूलं सुपर्णविमेनिरे 10 योजन विस्तीर्णा 30 योजनमायता छायावानरसिंहस्य जवे चारुतरा भव श्वेताभ्रघनराजीव वायुपुत्रानुगामिनी तस्य सा सुषुभे छायापतिता लवनाम्बसि सुषुभे स महातेजा महाकायो महाकपि वायुमार्गे निरालम्बे पक्षवानिव पर्वत येनासो याति बलवान् वेगेन कपिकुञ्जरा तेन मार्गेण सहसा द्रोणीकृते वार्णवा अपहते पक्षिशृङ्गानां पक्षिराजीव व्रजन् हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा पाण्डुरारुणवर्णानि नीलमञ्जिष्टकानि च कपिना कृष्यमाणानि महाभ्राणि चकाशिरे प्रविशन्नभ्रजालानि निस्वपन् स पुनः पुनः प्रच्छन्नस्य प्रकाशस्य चन्द्रमा इव दृश्यते प्लवमानं तु तं दृष्ट्वा प्लवगं त्वरितं तदा बभृशुस्तत्र पुष्पाणि देवगन्धर्वचारणा तथा पुनहितं सूर्या प्लवन्तं वानरेश्वरं शिसेवे च तदा वायुरां कार्यार्थसिद्धये ऋषयस्तुष्टुवश्चैनं प्लवमानं विहाय सा जगुश्च देवगन्धर्वा प्रशंसन्तो वनौकशं नागाश्च तुष्टुपुर्यक्षा रक्षांसि विविधानि च प्रेक्ष्य सर्वे कपिवरं सहसा वितक्लमम् तस्मिन् प्लवक शार्दूले प्लवमाने हनुमति इक्ष्वाकुकुलमानार्थे चिन्तयामास सागरः साहाय्यं वानरेन्द्रस्य यदि नाहं हनुमता करिष्यामि भविष्यामि सर्वाच्यो विवक्षताम् अहमिक्ष्वाकुनाथेन सगरेण विवर्धितः इक्ष्वाकुसचिवः साहाय्यं तन्नार्हत्यवसादितुं तथा मया विधातव्यं विश्रमे यथा कपिशेषं च मयि विश्रान्तः सुखी ज्योति तरिष्यति इति कृत्वा मतिं साध्वीं समुद्रस्सन्नमम्बसि हिरण्यनाभं वैनाकं वाचगिरिशतमं त्वां यासुरसङ्गानां देवराज्ञा महात्मना पातालनिलयानां हि परिगः सन्निवेशिता त्वमेषं ज्ञातविरजानः पुनरेवोत्पतिष्यतां पातालस्याप्रमेयस्य द्वारमावृत्य तिष्ठसि तेजगुर्दमधस्यैव शक्तिस्ते शैलवर्धितुं तस्मात् संचोदयामि त्वामुत्तिष्ठ गिरिशत्तमः स एष कपिशार्दूलस्त्वामुपर्जेति वीर्यवान् हनुमान् राम कार्यार्थी भीमकर्मा क्षमाप्लुतः अस्य सायं मया कार्यम् इक्ष्वाकुकुलवर्तिना मम इक्ष्वाकवः पूज्याः परं पूज्यतमास्तव कुरु साचिव्यमस्माकं नः कार्यमतिक्रमेत् कर्तव्यमकृतं कार्यं सतां मन्यमुदीरयेत् सलिलादुर्मुत्तिष्ठतिष्ठत्पेश कपिस्त्वयि अस्माकमतिथि सेवा पूज्यस्य प्लवताम्बरः चामिकर्मः नावादेव गन्धर्वसेवितः हनुमान्स्त्वयि विश्रान्तस्ततः शेषं गमिष्यति काकुत्स्थस्य निशंस्यं च मैथिल्या स विभाषणं श्रमं च प्लवगेन्द्रस्य समीक्षोत्थातुमर्हसि हिरण्यगर्भो मैनाको निशम्य लवनाम्बरः उत्पपातजलात् तूर्णं महाद्रुमलतावृतः स सागरजलं भित्त्वा बहुवात्युच्छितस्तदा यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः स महात्मा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गानि सागरेण नियोजिता सात कुंभमयी श्रृंगे सकिन्नर महोडगे आदित्योदय संकाशे रुल्लिखद्भिरिवाम्बरं तस्य जाम्बुनदे श्रृंगे पर्वतस्य समुत्थिते आकाशं शस्त्र संकाशम् अभवत् काञ्चन प्रभं जातरूपमयी श्रृंगे विराजमानैर्महाप्रभे आदित्य सत्संकाश सोऽभवत् गिरिशत्तमः समुत्थितमशङ्गेन हनुमान् अग्रतः स्थितं मध्ये लवण
तो यस्य विघ्नोऽयमिति निश्चितः स तमुच्यतमत्यर्थं महावेगो महाकपि वृषा पातयामास जीमूतमिव मारुतः स तदा साधितस्तेन कपिना पर्वतोत्तमः बुद्ध्वा तस्य हरिर्वेगं जहर्ष च ननाद च तमाकाशगतं वीरम् आकाशे समुपस्थितः प्रीतो हृष्टमना वाक्यम् अब्रवीत् पर्वतः कपिम् अनुसन्धारयन् रूपम् आत्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तमः निपत्यमं शृङ्गेषु सुखं विश्रम्य गम्यतां राघवस्य कुले जाते रुदधि परिवर्धितः स त्वं राम हिते युक्तं प्रत्यर्च्यति सागरः कृते च प्रतिकर्तव्यम् एष धर्मः सनातनः स्वयं तत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहं बहुमानात् प्रचोदितः योजनानां शतं चापि कपिरेश क्षमाप्लुतः तव सानुषु विश्रान्तः शेषं प्रक्रमताम् इति तिष्ठत्वं हरिशार्दूलमयि विश्रम्य गम्यतां तदिदं गन्धवत् स्वादु कन्दमूलफलं बहु तदा स्वाद्य हरिश्रेष्ठः विश्रान्तोद्गमिष्यसि अस्माकमपि सम्बन्धः कपिमुख्य त्वयास्ति वै प्रख्यातस्त्रिषु लोकेषु महागुण परिग्रह वेगवन्ता प्लवन्तु जे प्लवगा मारुतात्मज तेषां मुख्यतमं मन्ये तात्वामहं कपिकुञ्जरः अतिथिः किल पूजारः प्राकृतोऽपि विजानता धर्मं जिज्ञासमानेन किं पुनर्जादृशो भवान् त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जरः पूजिते त्वयि धर्मज्ञे पूजां प्राप्नोति मारुतः तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणं पूर्वं कृतयुगे तातः पर्वताः पक्षिणो भवन्तेऽपि जगमुर्दिशा सर्वा गरुडा इव वेगिनः ततस्तेषु प्रयातेषु देवसङ्घाः सहर्षिभिः भूतानि च भयं जग्मुस्तेषां पतनशङ्कया ततः क्रुद्धः सहस्राक्ष पर्वतानां शतक्रतो पक्षांश्चिच्छेद वज्रेण ततः शतसहस्रशः स मामुपगतः क्रुद्धो वज्रमुद्यम्य देवराट् ततोऽहं सहसा क्षिप्तः स्वस्नेन महात्मनः अस्मिन् लवन्तो ये च संप्रक्षिप्ता प्लवगोत्तमा गुप्तपक्षः समग्रश्च तव पितराभिरक्षितः ततोऽहं मानयामि त्वं मान्यो सिमं मारुते त्वया ममैष्यं बन्धः कपि मुख्य महागुणः अस्मिन् एवं गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमनः कर्तुं त्वमर्हसि महामते सर्वं मोक्षाय पूजां च ज्ञान हरिषत्तमः प्रीतिं च मम मान्यस्य प्रीतोऽस्मि तव दर्शनात् एवं मुक्तः कपिश्रेष्ठस्तं नगोत्तमम् अब्रवीत् प्रीतोऽस्मि कृतमातिथ्यं मन्युरेशोपनीयतां तरते कार्यकालो मे हस्याप्यति वर्तते प्रतिज्ञा च मया दत्ता न स्थातव्यमिहान्तरा इत्युक्त्वा वाणिना शैलम् आलभ्य हरिपुङ्गवा जगाम आकाशमावेश्य वीर्यवान् प्रहसन् निपः स पर्वतसमुद्राभ्यां बहुमानादवीक्षितः पूजितस्वपन्नाभिराशिर्भिरभिनन्दितः अथोर्ध्वं दूरमागत्य हित्वा शैलमहार्णवो पितुः पन्थानमासाद्य जगाम विमलेऽम्बरे भूयस्वर्ध्वं गतिं प्राप्य गिरिं तमवलोकयन् वायुसूनुर्निरालम्बो जगाम कपिकुञ्जरः तद्वितीयं हनुमतो दृष्ट्वा कर्मसु दुष्करं प्रशंसोऽसुराः सर्वे सिद्धाश्च परमर्षयः देवताश्च भवन् हृष्टास्तत्रस्थास्तस्य कर्मणः काञ्चनस्य सुनाभस्य सहस्राक्षस्य वासवः उवाच वचनं धीमान् परितोषात् सगद्गदं सुनाभं पर्वतश्रेष्ठं स्वयमेव शचीपति हिरण्यनाभ शैलेन्द्र परितुष्टोऽस्मि ते भृशम् अभयं ते प्रयच्छामि गच्छ सौम्य यथा सुखम् गच्छ सौम्य यथा सुखं सायं कृतं ते सुमहद्विश्रान्तस्य हनुमतः क्रमतो योजनशतं निर्भयस्य वये सति रामस्य हिताय एव याति दाशरथे कपि सत्क्रियां कुर्वता शक्त्या तोषितोऽस्मि दृढं त्वया स तत्प्रहर्षमलवत् विपुलं पर्वतोत्तमा देवतानां पतिं दृष्ट्वा परितुष्टं सतक्रतुं स वै दत्तवरः शैलो बभूवावस्थितस्तदा हनुमांश्च मुहूर्तेन व्यतिचक्रां सागरं ततो देवाः सगन्धर्वाः सिद्धाश्च परमर्षया अब्रुवन् शङ्कासं सुरतां नागमातरम् अयं वातात्मजः श्रीमान् प्लवते सागरोपरि हनुमान् नाम तस्य त्वं मुहूर्तं विघ्नमाचर राक्षसं रूपमास्थाय सुघोरं पर्वतोपमं दंशाकालं पिङ्गाक्षं वक्त्रं कृत्वा नभस्पृशं बलमिच्छामहे ज्ञातुं भूयश्चास्य पराक्रमं त्वां विजयसत्युपायेन विषादं वा गमिष्यति एवं मुक्ता तु सा देवी देवतैरविसत्कृता समुद्रमध्ये सुरसा बिभ्रति राक्षसं वपुः विकृतं च विरूपं च सर्वस्य च भयावहं प्लवमानं हनुमन्तमावृत्येदमुवाच मम भक्ष प्रतिष्ठस्त्वम् ईश्वरेर्वानरसव अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननं वरे स्फुरा दत्तो मम धात्रेति सत्परा व्याधाय भक्तं विप्लवं स्थिता सा मारुते पुरः एवं मुक्ता सुरसया प्रहृष्टवदनो ब्रवीत् रामो दासथिर्नाम प्रविष्टो दण्डकावनं लक्ष्मणेन स भ्रात्रा वैदेह्या चापि भार्यया अन्यकार्यविसक्तस्य बद्धवैरस्य राक्षसे तस्य सीता हृता भारदा रावणेन यशस्विनी तस्या सकाशं दूतोऽहं गमिष्ये राम शासनात् कर्तुमर्हसि रामस्य साहाय्यं विषयवासिनी अथवा मैथिलीं दृष्ट्वा रामं चाकृष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते एवं मुक्ता हनुमता सुरसा कामरूपिणी अब्रवीन्नातिवर्तेन्मां कस्य देशवरो मम तं प्रयान्तं समुद्वीक्ष्य सुरसा वाक्यम् अब्रवीत् बलं जिज्ञासमाना सा नागमाता हनुमता निविश्य वदनं मेद्य गन्तव्यं वानरोत्तमा वरे स्फुरा दत्तो मम धात्रेति सत्परा व्याधाय विपुलं वक्त्रं स्थिता सा मारुते पुरः एवं मुक्ता सुरसया क्रुद्धो वानरपुङ्गवः अब्रवीत् कुरु वै वक्त्रं येन मां विसहिष्यसि इत्युक्त्वा सुरसां क्रुद्धो 10 योजनमायतां 10 योजन विस्तारो हनुमान अभवत् तदा तं दृष्ट्वा मेघसङ्काशं 10 योजनमायतं चकार सुरसाप्याश्च
तास्यं विंशतियोजनमायतं हनुमांस्तु ततः क्रुद्धस्त्रिंशद्योजनमायतः चकार सुरसा वक्त्रं चत्वारिंशत् तथोच्छ्रितं बभूव हनुमान् वीरः 50 योजनोच्छ्रितः चकार सुरसा वक्त्रं 60 योजनमुच्छ्रितं तदेव हनुमान् वीरः 70 योजनोच्छ्रितः चकार सुरसा वक्त्रं 80 योजनोच्छ्रितं हनुमान् अनलप्रख्यो 90 योजनोच्छ्रितः चकार सुरसा वक्त्रं 100 योजनमायतम् तदृष्ट्वा व्यादितं त्वास्यं वायुपुत्र सबुद्धिवान् दीर्घजीवं सुरसया सुभीवं नरकोपमं स्वसंक्षिप्त्यात्मना कायं जीमूतिव मारुति तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्ठमात्रका शोभिपद्यात् तद्वक्त्रं निष्पत्य च महाबलान्तरिक्षे स्थितः श्रीमानिदं वचनमब्रवीत् प्रविष्टोऽस्मि हिते वक्त्रं दाक्षायणी नमोऽस्तुते गमिष्ये यत्र वैदेही सत्यस्यासीद् वरस्तव तं दृष्ट्वा वदनान्मुक्तं चन्द्रं राहुमुखादिव अब्रवीत् सुरसादेवी स्वेन रूपेण वानरम् अर्थसिद्धे हरिश्रेष्ठ गच्छ सौम्य यथा सुखं सम्मानाय च वैदेहीं राघवेन महात्मना तत्ततीयं हनुमतो दृष्ट्वा कर्मसुदुष्करं साधु साध्वीति भूतानि प्रशंसन् स्वस्तदा हरिं स्वसागरमनादृश्यमभिहत्य वरुणालयं जगामाकाशमाविश्य वेगेन गरुडोपमा सेविते वारिधाराभिपद्गैश्च निसेविते चरिते कैशिकाचार्ये रेडावत निसेविते सिंहकुञ्जर शार्दूल पद्गोरगवाहनै विमानैः सम्पतद्भिश्च विमलैः समलङ्कृते भद्रासनि समस्पर्शै पावकैरिव शोभिते कृतपुण्यैर्महाभागे स्वर्गजिर्भिरधिष्ठिते बहता हव्यमत्यन्तं सेविते चित्रभानुना ग्रह नक्षत्र चंद्रार्क तारागण विभूषिते महर्षिगण गंधर्व नागयक्ष समाकुले विविक्ते विमले विश्वे विश्वावसुनि सेविते देवराज गदाक्रांते चंद्र सूर्यपथे शिवे विताने जीवलोकस्य विदते ब्रह्म निर्मिते बहुशा सेविते वीरैर्विद्याधर गणैर्विते जगाम वायु मार्गे च गरुतमानिव मारुति हनुमान मेघजालानि प्राकर्षन् मारुतो यथा काला गुरु सवर्णानि रक्तपीत सितानि च कपिना कृष्यमानानि महाभ्राणि चकाशिरे प्रविशन् नव्रजालानि निष्पतं च पुनः पुनः प्राविशेन्दुरिवावाति निष्पतं प्रविशन् सदा प्रदर्श्यमाना सर्वत्र हनुमान मारुतात्मजा भेजेम्बरं निरालम्बं पक्षयुक्त इवाद्रीडात् प्लवमानं तु तं दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी अद्य दीर्घस्य कालस्य भविष्यं यहमासिता इदं मम महासत्त्वं जिरस्य वशमागतमिति संचिन्त्य मनसा छायामस्य समाक्षिपत् छायायां गृह्यमानायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पङ्गुकृत पराक्रमः प्रतिलोमेन वातेन महानौरिव सागरे तीर्घूर्ध्वमधस्यैव वीक्षमाणस्तदा कपिः ददर्श स महासत्त्वमुत्थितं लवणाम्बसी तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननां कपिराज्ञा यथाख्यातं सप्तमद्भुतदर्शनं छायाग्राही महावीर्यं तदिदं नात्र संशय शतं बुद्ध्वार्थ तत्त्वेन सिंहिकां मतिमान् कपिः व्यवर्धत् महाकाय प्रावृषिव बलाक तस्य सा कायमुद्वीक्ष्य वर्धमानं महाकपिः वक्त्रं प्रसारयामास पातालं वर्षन्निभं घनराजीव गर्जन्ति वानरं समभिद्रव स्वदर्शतस्तस्या विकृतं सुमान्मुखं कायमात्रं च मेधावी मर्माणि च महाकपिः स्वतस्या विकृते वक्त्रे वज्रसंहरणः कपिः संक्षिप्य मुहुरात्मानं निपात महाकपिः आसीत् तस्या निमज्जन्तं ददृशो सिद्धचारणाग्रस्यमानं यथा चन्द्रं पूर्णं पर्वणि राहुणा ततस्तस्या नखैस्तीक्ष्णैर्मर्माणि उत्कृत्य वानरः उत्पपाताथ वेगेन मनः सम्पात विक्रमः तां तु दृष्ट्या च धृत्या च दाक्षिण्येन निपात्य सः कपिः प्रवीरो वेगेन बभृधे पुनरात्मवान् हृत्सा हनुमता पपात विदुराम्बसि स्वयं भुवैव हनुमान् श्रेष्ठस्तस्या निपातने तां वानरेणासु पतितां वीक्ष्य सिंहिकां भूतान्याकाश्चारिणी तमुचुः प्लवगोत्तमं भीममधिकृतं कर्म महात्सत्त्वं त्वया हतं साधयार्थमभिप्रेतमरिष्टं प्लवताम्बर यस्यत्पीतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यं स्वकर्मसु न सीदति स्वतः संपूजिता पूज्य प्रतिपन्न प्रयोजने जगामाकाशमाविश्य पन्नगासनवत् कपि प्राप्त भूयिष्ठपारस्तु सर्वतः परिलोकयन् योजनानां सतस्यान्ते वनराजिं ददर्श च पतन्नेव विविधद्रुमभूषितं द्वीपं शाखा मृगश्रेष्ठो मलियोपवनानि च सागरं सागरानुपं सागरानुपजान् ध्रुवान् सागरस्य च पत्नीनां मुखान्यपि विलोकयन् स महाव्यक्षङ्कासं समीक्षात्मानमात्मवान् निरुन्धन्तमिवाकाशं चकारमतिमान् मतिं कायवृद्धिं प्रवेगं च मम दृष्ट्वैव राक्षसा मम मयि कौतूहलं कुर्जुरिति मेने महामति तथा शरीरं संक्षिप्य तन्मयि दर्शन्निभं पुनः प्रकृतिमापेदे वीतमोहिवात्मवान् तद्रूपमति संक्षिप्य हनुमान् प्रकृतो स्थिता त्रीन् क्रमाणि विक्रम्य बलिविर्जहरो हरिः सचारुणाना विधरूपधारी परम समासाद्य समुद्रतीरं परीरसख्यं प्रतिबन्धरूप समीक्षितात्मा समवेक्षितार्थ ततः सलम्बस्य गिरेः समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्दालक नारिकेले महाभ्रकूट प्रतिमो महात्मा ततस्तु सम्प्राप्य समुद्रतीरं समीक्ष्य लङ्कां गिरिवर्जमूर्धने कपिस्तु तस्मिन् निपपात पर्वते विधूय रूपं व्यथयन् मृगद्विजान् ससागरं दानवपन्नगायुतं बलेन विक्रम्य महोर्मिमालिनं निपत्य तीरे च महोदधेस्तदा ददर्श अमरावतीमिव जय जय श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे प्रथमा सर्गः। ओम श्री सीताराम चंद्रार्पणम् अस्तु। ओम श्री सीताराम।